इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचिका निधेतिवारी। आदौ मुख्यवार्ताः। प्रधानमन्त्री नरेन्द्र मोदी ब्रुनेई सिंगापुर देशयोः त्रिदिवसीय यात्रायाम् अस्ति। अत्रावसरे असौ अवदत् यत् उभौ देशौ भारतस्य एक्ट ईस्ट नीतौ भारत प्रशान्त दृष्टिकोण इत्यस्मिन् च महत्वपूर्णौ सहभागिनौ स्तः। राष्ट्रपति पदासीना द्रौपदी मुर्मू वर्या अभिव्यक्तवती यत् सर्वैः शैक्षणिक संस्थानैः बालिकानां कृते सुरक्षापूर्वकं वातावरणं निर्मातव्यम्। विश्वबैंक इत्यनेन वर्तमान वित्तवर्षाय भारतस्य सकल गृहोत्पादस्य वृद्धिमूल्यं 7% यावत् कृतमस्ति। अपि च भारतस्य रोहन बोपन्नायाः इंडोनेशियायाः अल्दिला सुज्जियादी इत्यनयोः युगलम् अमेरिका ओपन टेनिस क्रीडायाः प्रागुपान्त्यचक्रं प्रविष्टम्। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी ब्रुनेई सिंगापुर देशयोः स्वकीयायाः यात्रायाः प्रथमे चरणे अद्य अपराह्ने बन्दरसेरी बेगवान नगरं प्राप्तवान्। विशिष्टरूपेण प्रधानमन्त्रिणः मोदीवर्यस्य आगमनसमये युवराज्ञा हाजी अल मोहतादी बिल्लाह वर्येण तस्य स्वागतसत्कारं कृतम्। ब्रुनेई अन्ताराष्ट्रिय विमानस्थानके श्रीमोदीवर्यस्य औपचारिकं स्वागतम् अभवत्। भारतीय प्रधानमन्त्रिणः ब्रुनेई देशस्य एषा प्रथमा द्वैपाक्षिक यात्रा अस्ति। अवधेयं वर्तते यत् भारत ब्रुनेई देशयोर्मध्ये राजनैतिक सम्बन्धानां स्थापनायाः 40तमस्य वार्षिकोत्सवस्य अवसरे एषा यात्रा भवति। इतः पूर्वं स्वकीये प्रस्थानवक्तव्ये श्रीमोदिना आशा प्रकटिता यत् अनया यात्रया ब्रुनेई सिंगापुर देशाभ्यां व्यापकेन आसियान प्रदेशेन च सह भारतस्य सहभागित्वम् इतोऽपि सुदृढं भविष्यति। असौ प्रोक्तवान् यत् उभौ देशौ भारतस्य एक्ट ईस्ट नीतौ भारत प्रशान्त दृष्टिकोणम् इत्यस्मिन् च महत्वपूर्णौ सहभागिनौ स्तः। अग्रे सः अवदत् यत् भारत ब्रुनेई इत्युभाभ्यां परस्पर राजनैतिक सम्बन्धानां 40 वर्षाणाम् उत्सवः मान्यते। अपरत्र सः सुल्तान हाजी हसनल बोल्किया इत्यनेन राजपरिवारस्य अन्यैः सम्मानितैः सदस्यैः च सह मेलनस्य प्रतीक्षायाम् अस्ति। श्रीमोदी श्वः स्वयात्रायाः द्वितीये चरणे सिंगापुरदेशं गमिष्यति। सः अकथयत् यत् राष्ट्रपतिः थर्मल षण्मुगरत्नम, प्रधानमन्त्री लॉरेंस वोंग, वरिष्ठमन्त्री ली सियेन लुंग, वरिष्ठमन्त्री गो चोक तोंग इत्येतान् मिलितुं प्रतीक्षति। राष्ट्रपति पदासीना द्रौपदी मुर्मू वर्या अभिव्यक्तं कृतवती यत् सर्वैः शैक्षणिक संस्थानैः बालिकानां कृते सुरक्षापूर्वकं वातावरणं निर्मातव्यम्, यतो हि ताः देशस्य विकासस्य अभिन्नाङ्गत्वेन भागं वहन्ति। राष्ट्रपतिः अद्य पुणे नगरे सिम्बॉसिस विश्वविद्यालयस्य 21तमे दीक्षान्त समारोहे सम्बोधयन्ती आसीत्। अत्रावसरे अनया लैंगिक समानतां प्रति विश्वविद्यालयस्य प्रयासाः अपि प्रशंसिताः। अपि च 11 स्वर्णपदक विजेतृषु 8 महिलाः सन्ति इति उररीकृत्य उपक्रमाः अपि अभिनन्दिताः। अत्रावसरे शिक्षामन्त्री चन्द्रकान्त पाटिलः उपस्थितः आसीत्। अवधेयं वर्तते यत् एतस्मिन् विश्वविद्यालये 85 देशेभ्यः समागताः छात्राः पठन्ति, ये राष्ट्रपतिं पुरतः स्वदेशस्य ध्वजार्पणं कृतवन्तः। विश्वबैंक इत्यनेन वर्तमान वित्तवर्षाय भारतस्य वृद्धेः पूर्वानुमानं 6.6% संवर्ध्य 7% यावत् कृतमस्ति। अन्ताराष्ट्रिय वित्तीय संस्थानेन संसूचितं यत् देशस्य आर्थिक वृद्धिः मध्यमावधौ प्रबला भविष्यति, या निजोपभोगः, निवेशः चेत्यादिभिः प्रमुखैः कारकैः प्रेरिता अस्ति। इदं वक्तव्यम् अन्ताराष्ट्रिय मुद्राकोषस्य आशान्वितं दृष्टिकोणं द्योतयति, येन वर्तमान वित्तवर्षस्य कृते भारतस्य सकल गृहोत्पादस्य वृद्ध्यानुमानमपि संशोध्य 20 अंकैः सह संवर्ध्य 7% यावत् कृतम् आसीत्।
प्रियाः श्रोतारः, संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ च न्यूज ऑन एआईआर इति चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। झारखण्ड भाजपेति दलेन झारखण्डे प्रचण्डातपकारणेन आबकारी आरक्षि बलानां पदाय शारीरिक परीक्षणावधौ मृतकानां पीडितेभ्यः प्रत्येकं परिवार सदस्येभ्यः 1 लक्ष कोटि रूप्यकाणां अनुग्रह राशिं प्रदातुं घोषणा कृतास्ति। परीक्षायाः अवधौ 12 प्रत्याशिनां मृत्युरभवत्। झारखण्ड भाजपा विधानसभा निर्वाचनस्य सह प्रभारी असमस्य मुख्यमन्त्री हेमन्त बिस्वा सर्मा च सबलं प्रोक्तवान् यत् भाजपादलं राष्ट्रिय मानवाधिकारायोगं शारीरिक परीक्षणे सम्मिलितानां प्रत्याशिनां मृत्योरन्वीक्षणं विधातुं सम्प्रार्थयिष्यति। श्री शर्मा प्रोक्तवान् यत् हेमन्तसोरेन सर्वकारेण मृतकानां परिवारेभ्यः 50 लक्ष रूप्यकाणां साहाय्यराशिः प्रत्याशिनां परिजनाय आजीविका च प्रदातव्या। यदि सर्वकारः इदं कर्तुं विफलः भविष्यति चेत् भाजपादलस्य सत्तारूढे सति तेषां परिवारेभ्यः आजीविका प्रदान करिष्यते। ध्यानास्पदं वर्तते यत् झारखण्डे अस्मिन् एव वर्षे विधानसभा निर्वाचनमपि वर्तते। आन्ध्रप्रदेशे विजयवाड़ा जनपदे जलौघस्थितिः गभीरा दृश्यते। कृष्णानदीं निकषा सर्वाणि क्षेत्राणि प्रभावितानि सन्तीति। केषुचित्तु भागेषु जलस्तरं शीर्षतां प्राप्नोति। जलौघस्थितिं दृष्ट्वा मुख्यमन्त्रिणः चन्द्रबाबू नायडोः नेतृत्वे आन्ध्रप्रदेश प्रशासनेन साहाय्योद्धारकार्याणि द्रुतगत्या विधीयन्ते। जलौघस्थित्या 16 जनाः मृत्युम् उपगताः। अत्रावधौ भारतर्तु विज्ञान विभागेन गुजरात राज्ये अतिवृष्टेः सम्भावना अथ च पश्चिमीय मध्यप्रदेश महती वृष्टिः च प्रकल्पिता। ऋतुविभागेन असम, मेघालय, नागालैंड, मणिपुर, मिजोरम, त्रिपुरा, केरल, माहे, पश्चिमोत्तर प्रदेशेष्वपि श्वः यावत् महती वृष्टिः पूर्वानुमानिता। मार्ग परिवहन राजमार्ग मन्त्री नितिन गडकरी प्रावोचत् यत् मार्गेषु जनानां सुरक्षा सर्वोपरि अस्तीति। अद्य नवदिल्ल्यां टनलिंग इंडिया इत्याख्यस्य द्वितीय संस्करणम् अभिभाषयन् श्री गडकरी अवदत् यत् वृष्टि, भूस्खलन, जलप्लावन इत्येतानि संकटानि विरुध्य स्थायि समाधानस्य आवश्यकतायै बलं प्रदत्तवान्। श्री गडकरी अग्रे प्रत्यपादयत् प्रशासनेन भारतं $5 ट्रिलियन मितस्य अर्थव्यवस्थां निर्मातुं कार्यं समाचर्यते। असौ परियोजनानां सफलतायै सिद्धप्राप्त प्रौद्योगिक्याः आर्थिक व्यवहार्यतायाः निर्मितोत्पादस्य च विपणनेऽपि सुदृढतया बलं दत्तवान्। सम्मेलनावधौ श्री गडकरी फिक्की क्रिसल इत्यस्य एकस्य ज्ञान प्रतिवेदनस्यापि अनावरणं कृतवान्। एक पेड़ मां के नाम इति एतस्य वृक्षारोपणाभियानस्य अन्तर्गतं साम्प्रतं यावत् 250 कोटितः अधिकाः वृक्षाः रोपिताः। एकस्मिन् सामाजिक संचार सन्देश पटले पर्यावरण वन जलवायु परिवर्तन मन्त्री भूपेन्द्र यादवः प्रख्यापितवान् यत् अभियानमिदं कीर्तिमतरूपेण समङ्कितम्। ध्यातव्यमस्ति यत् विश्व पर्यावरण दिवसावसरे प्रधानमन्त्रिणा नरेन्द्रमोदिना अभियानमिदं समारब्धम्। अपि च क्रीडावार्तायां भारतस्य रोहन बोपन्नायाः इण्डोनेशियायाः अल्दिला सुज्जियादे इत्यनयोः युगलम् अमेरिका ओपन टेनिस क्रीडायाः प्रागुपान्त्यचक्रं प्रविष्टम्। बोपन्ना सुज्जियादी इत्यनयोः युगलेन द्वितीयचरणस्य क्रीडायाम् ऑस्ट्रेलियायाः जॉन पियर्स चेक गणराज्यस्य कैटरीना सिनियाकोवा इत्यनयोः युगलं क्रमशः 6 अंकान् विरुध्य 0 क्रीडनाङ्केन 6 अंकान् विरुध्य 7 क्रीडनाङ्कैः 7 अंकान् विरुध्य 10 क्रीडनाङ्कैः च पराजितम्। अपरत्र बोपन्ना मैथ्यू एब्डेन इत्यनयोः युगलेन द्वितीयचरणे स्वकीयं स्थानं सुनिश्चितं कृतम् अस्ति। इति वार्ताः।